श्रीनिवासस्वामिनः दिव्यसन्निधौ अस्मिन् देशे वर्तमानेन व्यावहारिक चान्द्रमानेन प्रभवादि षष्टि संवत्सराणां मध्ये शुभनक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ श्री श्रीनिवासस्वामिनः प्रीत्यर्थं मम గోత్రోద్భవస్య భక్తులందరూ కూడా మీ యొక్క గోత్రం చెప్పుకోవాలి. ధర్మపత్ని సమేతస్య ఇప్పుడు మీ పేరు మీ భార్య పేరు చెప్పుకోవాలి. సహ కుటుంబానాం ఇప్పుడు మీ కుటుంబ సభ్యుల పేర్లు కోరికలను ప్రార్థనలను స్వామివారికి విన్నవించుకోవాలి. सह कुटुंबानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध पुरुषार्थ फलसिद्ध्यर्थं इष्ट काम्यार्थ सिद्ध्यर्थं श्री श्रीनिवासस्वामिनः करुणाकटाक्ष वीक्षण परिपूर्ण सिद्ध्यर्थं लोकक्षेमार्थं श्रीभूमिनीला समेतस्य श्री श्रीनिवासस्वामिनः कल्याणोत्सवं श्री वैखानस दिव्य आगमोक्त प्रकारेण अहम आचार्य मुखेन कारयिष्ये सर्वं श्री श्रीनिवासार्पणमस्तु. सर्वमागरुपासतां श्रीलक्ष्मीनारायणाभ्यां नमः. श्रीमते विकनसे नमः. भृगुमरीत्यत्रिगस्यभ्यो नमः. इदं ब्रह्म पुणीमहे ब्रह्मा पुनातो निरुपमगुणसिन्धुर्नित्यलक्ष्मी समेतो निखिलगोवेद्यो निस्तुलो वेङ्कटेशः नचरणसमर्चासक्तभक्तौ करक्षीणसुकृतगे मे स्वाङ्घ्रिभक्तिन् वितन्वन् शुक्लां भ्रदरं विष्णुं शिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव वेद्याबलं देवबलं तदेव लक्ष्मीपदे देङ्ग्रेकं स्मरामि. श्रौतस्मार्तादिकं कर्मणि येन सूत्रितं तस्मै समस्तवेदार्थविदे विकनसे नमः. श्रीलक्ष्मीवल्लभारम्भां विकनो मुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां. भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः भगवतानुगृहीतो भगवतानुध्यातो भगवन् ध्यात्वा भगवत्कर्म करिष्यामि तद्भगवानुनितां प्राणानागम्याम्.
अस्यां श्रोतो श्रीभगवदाग्नगा भगवत्कैङ्कर्यरूपं श्रीमन्नारायणप्रीत्यर्थं वसुदेवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य शेषाचलनिवासिनः श्रीभूमिनीलासमेत श्रीश्रीनिवासस्वामिनः प्रीत्यर्थं श्रीवैकासभगवच्छास्त्रोक्तमार्गेण लोककल्याणार्थक्रियमाणवैवाहिकमहोत्सवकर्माङ्गं सद्योऽङ्गकर्माङ्गं रक्षाबन्धकर्माङ्गम् औपासनाग्नौ आघारकर्माङ्गं माङ्गल्याराधनकर्माङ्गं प्रधानहोमकर्माङ्गं राजहोमकर्माङ्गं सर्वोपकरणसिद्ध्यर्थं वृद्ध्यर्थं सर्वत्र प्रोक्षणार्थं पुण्यावाचनं करिष्ये आदौ विश्वक्सेनाराधनं करिष्ये मदङ्गं करकाराधनं करिष्ये ओं धारा सप्तसुसमानशेषो सरत्सरित्सो परिपूरितेषो अपोभिघ्नं प्रतिपादेशोत्ताकं सुरगं शर्म इदमापस्यवा श्रुतमा शान्ता शान्ततमा शुभा शुतमा पूता पूततमा पुण्या पुण्यतमा मेद्या मेद्यतमा अमृता अमृतरसाः पूता ब्रह्मपवित्रेण पूता सूर्यस्य रश्मिभिः ओं एते शतं वरुणगे सहस्रं विघ्निका पाशाविताः पुरुत्रा तेभ्यः देवा अमुञ्चन्दमरुतस्वस्त्या करके पाञ्चभौतिकमवाहयामि जले वर्णमवाहयामि वचे समावाहयामि रक्तामृतमवाहयामि सरस्वतीमवाहयामि वरुणाग्रमः इदमासनं वरुणाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि वरुणाग्रमः पुण्यपुष्पैः पूजयामि वरुणाग्रमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि वरुणाग्रमः सुप्रीतः सुप्रसन्ना वरदा भवतो विश्वक्सेनं तु दुर्बाहं शङ्खचक्रसमन्वितं जयापतिं शृङ्गकेतुं सुपुष्परदवाहनम् ओमाग्नेयोगस्मात् वजामहे त्वा विश्वे सदात्तं महितो न शम्भो विरजन्ते निदत्तां प्रैषामदेशोपधानामनादिः यामेशस्तां दरितां ददातो पद्माकरमण्डले ओं विशक्सेनमवाहयामि शान्तमवाहयामि हरमवाहयामि अमितमवाहयामि नित्यानपायनमवाहयामि तत्पत्नीं सूत्रवतीमवाहयामि वामे जगामवाहयामि विश्वक्सेनाग्रमः इदमासनं विश्वक्सेनाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनाग्रमः पुण्यपुष्पैः पूजयामि विश्वक्सेनाग्रमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सुपुण्याहं वाचयिष्ये वाचतां सुपुण्याहं करोमि कुरुष्व वसुतो प्रोक्षितम् अस्तु प्रजापतिप्रगतां प्रगतां भगवान् प्रजापतिः साम्यन्तघोराणि साम्यन्तपापानि साम्यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि साम्यन्तघोराणि साम्यन्तपापानि साम्यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि साम्यन्तघोराणि साम्यन्तपापानि साम्यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि अतो देवा अवन्तरागतो विष्णुर्विचक्रमे पृथिव्या सप्तधा इदं विष्णुर्विचक्रमे त्रेधानि ददे पदं समोढमस्य पाकं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यतगतो वतानि वस्पसे इन्द्रस्य गज्जस्सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरगः दिवि वचक्षुरादतं तद्विप्रासायुपण्यवोजाग्रवाकं वस्सविन्दते विष्णोर्यत्परमं पदं भद्रं कर्णेभिः शृणुगामदेवा भद्रं पश्येमाक्षविजत्राः स्तरैरङ्गैः सुष्ठुवाकं तस्तनोभिर्विषेमदेवगितं गिदागुः रतमिन्नुसरतो अन्तिदेवागत्रानश्चक्राजरसं तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मद्यारीरिता गर्गन्तोः अदिद्योऽन्तरिक्षमतिर्माता सपिता सपुत्रः विश्वे देवा अतिथिः पञ्चजना मयितिर्जनवृद्धित्वं यत्पुण्यं विषं यदा वै सूर्यपदेति अथ नक्षत्रण्डगति यावत् सूर्यो गच्छेत् यत्र गण्यं पश्येत् तावत् कुर्वीत यत्कारी स्यात् पुण्यः एव कुरुते प्राणानागम्य अस्यां श्रुतो सिनास्तुनः वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्मणि पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं कर्मणोऽस्तु स्वस्ति न इंद्र वज्रस्वास्तु न पूषा विश्ववेदाः स्वस्ति नस्ताक्षोरिष्णो प्राणानागम्य अस्यां शोतो सिन्वास्वरः वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्मणि पुण्यां वस्तिं भवन्तो ब्रुवन्तो कर्मणे स्वस्ति पुण्यां वस्तिं भवन्तो ब्रुवन्तो कर्मणे स्वस्ति पुण्यां वस्तिं भवन्तो ब्रुवन्तो कर्मणे स्वस्ति हृद्यास्म हव्यै नमसोमसद्य मित्रं देवमधिगन्नो अस्तु अनुराधा नविषा वर्धगन्तः हृदं जीविमरुदस्सवीराः प्राणानागम्य अस्यां शोतो सिन्वास्वरः वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्मणि पुण्याहं वृद्धिं भवन्तो ब्रुवन्तो
कर्मरजितां पुण्याहं वृद्धिं भवन्तो भ्रवन्तो कर्मरजितां पुण्याहं वृद्धिं भवन्तो भ्रवन्तो कर्मरजितां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोगष्टामयापवस्थानवोर्जयसाधना आपो जनगता जनः पवमानस्वर्जनः पवित्रनिदर्शनिः यः पोता सपनातमां पुरन्तमादेव जनाः पुरन्तमनमोधिगां पुरन्तविश्व आगमः चतवेद पवित्रवद पवित्रेण पुनाहिमां शुक्रेण देवतीत्यत अग्ने क्रत्वा क्रतो गुम्भृणो यत्ते पवित्रमक्षिषे अग्निवितमन्तरां ब्रह्मतेन पुनीमहे उमाभ्यां देवसवितः पवित्रेण सवेण च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति दैव्याघात् यस्यै वक्वे सनवा वीतरुष्टाः तयावनसमाद्येषो वयग्गस्यापदगौरगीनां वैश्वनरसविर्मा पुनातो वादप्राणेने शिरोमगो भूः द्यावा पृथिवीपगसापगोभिः वृतावरे यज्ञगे मा पुनीतां बृहद्भिः सविदस्त्रभिः वरजुष्टैर्देवन् आग्ने दक्षैः पुनाहिमां येन देवा पुनतां येनापो दिव्यङ्कसः तेन दिव्येण ब्रह्मणाम् इदं ब्रह्म पुनीमहे यः पावमानीरद्येते पृथिविस्संवृतकम्बसं सर्वकंसभूतमश्नाति स्वहितं मातरिष्वणाम् अवमानीर्योगद्येते पृथिविस्संवृतकम्बसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकम् अवमानी स्वश्चगनी हुदगाही पयस्वती पृथिविस्संवृतोर्जः ब्राह्मणे स्मृतकं पावमानीर्दिशन्तुनः इमं लोकमतो अमं कामान् समर्दगन्तुनः देवी देवैः समावृताः पावमानी स्वश्चगनी सुतगाघी कृतश्चतः प्रविसंवृतोर्जः ब्राह्मणे शमृतकं विधं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण अवमान्यः पुनन्तमां प्राजापत्यं पवित्रं हृदोद्यामकं विरण्मयं तेन ब्रह्मविदो भयं पूतं ब्रह्म पुनीमहे इन्द्रस्सु नीति सगमा पुनातो सोमस्वस्यावृणः समीच्या यमो राजा प्रवरुणाभिः पुनातमां चतुर्वेदामोर्जगन्त्या पुनातो तच्छम्यो रावणीमहे गातुं विज्ञागां धातुं विज्ञपतके दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिघातभेषजं षण्णास्तुद्यपदे सञ्चतुष्पदे ॐ शान्तिः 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 प्राच्यां देवार्पिचो मार्जगन्तां दक्षिणागां दशमाषाप्यचरो मार्जगन्तां प्रतीच्यां दिशिग्रहा प्रथवो मार्जगन्तामुदीच्यां दिस्यापमोषतगो वनस्पतगो मार्जगन्तामूर्ध्वागां यज्ञः संवत्सरो यज्ञपदर्मार्जगन्ताम् अदोतरादरेर्नाघेभ्यो मार्जगन्ताम् ॐ अणोरणीयान् मगतो महीयानात्मा गुहागां निहितो सृजन्तोः तमकृतं पश्यति वीतशोको धातुप्रसादात् महिमानमीशं सप्त प्राणा प्रवन्ति तस्मात् सप्ताचिदः समिदः सप्त जिह्वा सप्त इमे लोका यषुचरन्ति प्राणा गुहासगां निहिताः सप्त सप्त अतः समुद्रा गिरयः सर्वेऽस्मान् स्यन्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधगोरसाश्च येनैष भूतस्तुष्टत्यन्तरात्मा ब्रह्मा देवानां पदवी कवीनां सर्वप्राणां नगिशो मृगानां सेनो गर्भ्रानागस्वधर्वनानागं सोमः पवित्र मर्त्ये तिरेभन्ने वरुणाग्रमः विष्टक्सेनाग्रमः पुनः पुनरर्घ्यं पुनराचर्यं समर्पयामि यदा सकं विधास्तं प्रतिष्ठापयामि सपरार्थं क्षेमाय पुनरागमनाय च
समर्पयामि शेषाग्रमः इदमासनं शेषाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि याचमनीयं समर्पयामि शेषाग्रमः पुण्यपुष्पैः पूजयामि शेषाग्रमः गृहोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि ॐ स्वस्ति नो ममेतामस्विना भगस्वस्ति देवेतिर्नर्वणः स्वस्ति पूषा असुरो धातनः स्वस्ति द्यावा पृथिवीषु चेतुना स्वस्तगे वयो ब्रुवामहै सोमं वस्ति भुवनस्य गस्पतिः बृहस्पतिं सर्वागणं वस्तगे स्वस्तग आदित्यासो भवन्तु नः विश्वे देवानो अद्याढुस्तगे वैश्वानरो वसुरग्निस्वस्तगे देवामरुस्ते स्वस्ति नो रुद्रपात्तं हासः स्वस्ति मित्रा वरुणा स्वस्ति पद्ये रेवती स्वस्ति न इन्द्रश्चाग्निस्ति नो ओदिते कृते स्वस्ति पन्था मनोचरेम सूर्या चन्द्रमसा आविवा पुनर्तताग्नता जानता सङ्गमे महे स्वस्तगनं तार्क्ष्यमरिष्टणे महद्दोतं वागसं देवतानाम् असुरग्नमिन्द्रसकं समत्स बृहद्यसो नावमिवारुहेम अं होमुचमाङ्गिरसङ्गयञ्च स्वस्त्यात्रेगं मनसा जतार्क्ष्यम् प्रगतबानिश्रणं प्रपद्येषु सम्भादे शुभयन्नो अस्तु शुभगुं शुभम्
महोत्सकर्माङ्गमुपासनाग्नौ आघारं करिष्ये वां ये तोन्विन्द्रं स्तवामशुद्धं शुद्धेन साम्ना शुद्धैरुग्धैर्वा आवृद्धां संशुद्ध आसीर्वा नमत्तो इन्द्रः शुद्धो न आगहि शुद्धः शुद्धाभिरोतिभिः शुद्धोर्गिन्धारिगा शुद्धो मध्यः सौम्यः मयि देवाद्रुणमागसन्तां मय्याशीरस्तु मयि देवहूतिः देव्या होतारावृषन्तपूर्वैरुष्टास्याम तनुवा सुवीराः उद्दन्यमानमस्या अमेद्यं बपवाप्मानमजमानस्य गन्तो शिवार्षन्नो माता पृथिवी तोकसाता तत्सवतर्वरेण्यं भर्गो देवस्य धीमहि दिगागो न प्रचोदयात् ऋतप्रतीको गतगानिरग्नैर्कृते समिद्ध कृतमस्यान्नं गतपडस्वासरितो वहन्ते कृतं पिबन् सगदा यक्षिदेवान् अवतेरमन्यस्म सरस्तेरमन्यस्म देवसवितप्रसुवा तत्सुतर्वरेण्यं भर्गो देवस्य धीमहि दिगागो न प्रचोदयात् ब्रह्मजज्ञानं प्रथमं पुरस्तावसीमतस्तरुचो वेन आवह स भूज्ञापमास्य विष्टासश्च विष्णुदश्च वः ॐ ब्रह्माणमावाहयामि प्रजापतिमवाहयामि हिरण्यगर्भमवाहयामि पितामहमवाहयामि ब्रह्मण्यमः इदमासं सोमाभेनकं सोम अर्वन्तमासकं सोम वीरं कर्मण्यं दधातो साधान्यं दत्तमुदास्मै ॐ सोमवाहयामि यज्ञाङ्गमवाहयामि इन्दुमवाहयामि चन्द्रमवाहयामि सोमागर्मः इदमासरं ब्रह्मसोमादिभ्यो नमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि ब्रह्मसोमादिभ्यो नमः पुण्यपुष्पैः पूजयामि ब्रह्मसोमादिभ्यो नमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि समप्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयत्वन्नाकस्य पृष्ठेजमानोऽस्तु सप्तर्षीणाकं सुकृतां मित्रलोकस्तत्रेवं यज्ञमजमानं च देहि ॐ प्रोक्ष पात्रादातावमाधागा पवित्रे स्तो वैष्णव्ये स्तो यज्ञे स्तो वागपूते स्तो विष्णोर्मणसा पूते स्तो यज्ञस्य पावने स्तः दिवे त्वा अन्तरिक्षागत्वा पृथिव्यै त्वा पोषागत्वा आदित्यव्यञ्जनमसि ऊर्णां मृदन्तास्त्रणामि पाठस्थं देवेभ्यः विष्णवे नमः विष्णोस्तुपोऽसि इति प्राच्यां दक्षिणतो विष्णोस्तुपोऽसि उत्तरतो विष्णोस्तुपोऽसि पश्चिमतो विष्णोस्तुपोऽसि विष्णुमवाहयामि महाविष्णुमवाहयामि सदा विष्णुमवाहयामि व्यापिनाडमवाहयामि श्रुतासि घृतासि ध्रुवासि तारुणासि वनस्पत्यो देवेभ्यो छन्दस्व पृथिव्यापो गृहीष्यामि को वो गृह्णात् स वो गृह्णात् ब्रह्मन्नवप्रणेष्यामि यजमानवाचं यच्छ सोमावप्रणेष्यामि यजमानवाचं यच्छ प्रणययज्ञं देवतावर्धयत्तन्नाकस्य पृष्ठेजमानो अस्तु सप्तर्षीणाकं सुकृता मित्रलोकस्तात्रेयोगिमान् च देहि ॐ प्रणगा प्रणयत्तापो देवी संसादिगन्तुनः संविढन्तां दृढपात्राणि देवगज्जागैः दक्षिणप्रणितो ब्राह्मण तीर्थेन प्रजापतिमवाहयामि ब्रह्माणमवाहयामि इन्द्रमवाहयामि अग्निमवाहयामि सोमवाहयामि अग्निशोमानवाहयामि ब्रह्माणमवाहयामि इन्द्रमवाहयामि वसूनावाहयामि मरुतामवाहयामि रुद्राणावाहयामि अपौपस्पृश्याम् ओम श्रीविष्णुमवाहयामि बृहस्पतिमवाहयामि मित्रमवाहयामि वरुणमवाहयामि आदित्यानावाहयामि अश्विनामवाहयामि पूषणमवाहयामि कक्षमवाहयामि सोमवाहयामि औपासनिक विश्वान् देवान् सर्वदेवान् आवाहयामि आज्यपात्रे ओम ब्रह्मणेष्णुरपामि इन्द्रायष्णुरपामि वसुभ्योष्णुरपामि मरुद्भ्योष्णुरपामि रुद्रेभ्योष्णुरपामि आपावुपस्पृश्याम् ओम श्रीविष्णुरपामि बृहस्पतिष्णुरपामि मित्रायुष्णुरपामि वरुणायुष्णुरपामि आदित्येभ्योष्णुरपामि अस्यभ्यां दुष्णुरपामि पूष्णेष्णुरपामि कक्षायुष्णुरपामि अक्षते सोमायुष्णुरपामि औपासिज्ञष्णुरपामि निस्सेभ्यो देवेभ्यो सर्वदेवेभ्यो दुष्णुरपामि आज्यं तृप्पदश्रयामि चिरं तृप्पदश्रयामि आग्ने ज्योतिरसि समिध स्वाहा अमृतमसवारुणमसि अन्तर्गतं वक्षो अन्तरिता अरातयः प्रत्युष्टकं रक्ष प्रत्युष्टा अरातयः तिरुपतिस्थापनात् तच्चिद्देण सूर्यस्य तस्य विस्वाहा वाक्पतिस्थापनात् तच्चिद्देण सूर्यस्य तस्य विस्वाहा देवस्थासवितापनात् तच्चिद्देण सूर्यस्य रश्मिविस्वाहा करसम्पूर्णा वा समिधो गृहीत्वा मूलाघ्राभ्यां कृतज्ञस्पर्शयित्वा अभ्यर्च्य अक्षता आज्य
चिरुभिः इमामे नैष्टकाभ्य नमः सन्तो इंद्राय नमः अग्नये नमः यमाय नमः नृतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः जतवेसे नमः सहोसे नमः अजराप्रवे नमः यज्ञपुरुषाय नमः उदरमुन्यस्व उदरमुन्यस्व सहस्तिरमुन्यस्व देवसवितप्रसवा ओम अयंत यत्म आत्मजत वेदस्तेनेद्य सवर्धस्वदेर्दवर्तगतास्मान प्रजापतिमुत्सेनान्नाद्यन समेत स्वाहा वायुव्याधाग्नेगान्तं प्रजापतये स्वाहा निरुत्यादिशानान्तं इन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्याग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपौपस्पृश्य श्रीविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अश्विभ्यां स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा अक्षते सोमाय स्वाहा औपासनयज्ञाय स्वाहा यदस्वेभ्यो देवेभ्य स्वाहा स्वदेवेभ्य स्वाहा दर्व्याभिगार्या चलुं सावित्र्या गृहीत्वा जुक्वा व्यागतिर्जुहोति ओं भूस्वाहा ओं भवस्वाहा ओं शिवस्वाहा ओं भूद्भुवस्वस्वाहा अयतेरमग्गुस्ता सहस्रेरमग्गुस्ता देवसवितप्रासावीः प्राणानागम्याम् अस्यां श्रोतो श्री श्रीनिवासवनः वैवाहिकमहोत्सकर्माङ्गमुपासनाग्नो आघारान्तेश्वरलोपे मन्त्रलोपे नियमलोपे श्रद्धालोपे कालविपर्यासे कर्मविपर्यासे सर्वदोषप्रायश्चित्तार्थम् अतः देवदेवैष्णवतिर्घोष्ये अतिरमुन्यस्व उदरमुन्यस्व सहस्तिरमुन्यस्व देवसवितप्रसवाम् ॐ अतो देवा अवन्तनगत विष्णुविचक्रमे पृथिव्या सप्तधाभिस्वाहा इदं विष्णुविचक्रमे त्रेधानदधे पदं समोढमस्तवाकं सुरे स्वाहा त्रीणि पदाविचक्रमे विष्णुर्गोपा अथाभ्यः स्वधर्मान् धारयन् स्वाहा विष्णोः कर्माणि पश्यति गतोपदानि वस्पसे इन्द्रस्य गज्जस्सका स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः देवचक्षुरायुधग् स्वाहा तद्विप्रासोऽपि पञ्चमोजाग्रवाकं वस्समिन्दते विष्णोर्यत्परमं पदग् स्वाहा ॐ भूस्वाहा ॐ भुवस्वाहा ओं शवस्वाहा ओं भूद्भुवस्वस्वाहा अवितेरमग्गुस्ता सहस्तिरमग्गुस्ता देवसवितप्रासावीः लावण्य शृंगारराया लावण्य शृंगारराय लक्ष्मीनाथ ये वेळ नी विनोदानके दायनेमि लावण्य शृंगारराय लक्ष्मीनाथ ये वेळ नी विनोदानके दायनेमि लावण्य शृंगारराय పాలజలధి వంటిది పవ్వళించు నా మనసు గాలి ఊర్పులే కడళ్ళు కలదులోతు పాలజలధి వంటిది పవ్వళించు నా మనసు గాలి ఊర్పులే కడళ్ళు కలదులోతు చాలగ తొల్లి నీవు సముద్ర శాయివట చాలగ తొల్లి నీవు సముద్ర శాయివట ఈ లీల నీ వినోదానకే దాయనేమి లావణ్య శృంగారరాయ లక్ష్మీనాథ ఏ వేళ నీ వినోదానకే దాయనేమి లావణ్య శృంగారరాయ
నిక్కపు భూమి వంటిది నెలవుకో నా మనసు పెక్కులిన్ని యుగలవు పెరుగుచుండు నిక్కపు భూమి వంటిది నెలవుకో నా మనసు పెక్కులిన్ని యుగలవు పెరుగుచుండు పుక్కట తొల్లియు నీవు భూసతి మగడవట పుక్కట తొల్లియు నీవు భూసతి మగడవట ఎక్కువ నీ వినోదానకే రాయనేమి లావణ్య శృంగారరాయ లక్ష్మీనాథ ఏ వేళ నీ వినోదానకే రాయనేమి లావణ్య శృంగారరాయ భగవతో మహాపురుషస్య శ్రీమదాదినారాయణస్య అచింత్య ప్రణశక్త్యాభ్రయమానస్య మహాజలోకస్య మధ్యే పరిభ్రమమానానామనేకకోటి బ్రహ్మాండానాం ఏకతమే పృథవ్యప్తేజో వాయురాకాశమదహంకారం వ్యక్తావ్యక్తసప్తావరణైరావృతే అస్మిన్ మహతి బ్రహ్మాండే ఆధారశక్తి శ్రీవరాహ కూర్మానంతాష్టదిగ్గజో పరిప్రతిష్ఠితానాం అతల వితల సుతల తలాతల రసాతల మహాతల పాతాళాఖ్య సప్తలోకానామూర్ధభాగే భూలోకే భువర్లోక సువర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షల్లోకానాం అధోభాగే మహానాలాయమానస్య పణిరాజస్య దేశస్య సహస్రపణామణిమండలమండితే ఐరావత పుండరీకవామన కుముదాంజన పుష్పదంత సార్వభౌమ సొప్పటీకాఖ్య అష్టదిగ్దంతి శుండాత్తండోత్తంభితే అమరావతి తేజోవతి సంయమని రక్షోవతి సింధుమతి గంధవత్యలకావతి యశోవతీతి అష్టదేవపురీ విరాజితే ఇంద్రాగ్నేయమనిరుతి వరుణవాయు కుబేర ఈశానాఖ్య అష్టలోకపాలక పరిపాలితే లోకాలోకాచలవలగితే లవనేక్షుసురాసర్పతి క్షీరసద్దోదకాఖ్య సప్తార్నవ పరివృతే జంబూప్లక్ష కుశక్రౌంచ సాకసాల్మలీ పుష్కరాఖ్య సప్తద్వీపద్వీపితే మాహేంద్రమలయ వింధ్య పారియాత్రాఖ్య సప్తకులపర్వత విరాజితే భారత కిం పురుష హరీరావృత భద్రాశ్వకేతుమాల హిరణ్యకరకురు వర్షాఖ్య నవవర్షానాం మధ్యే భరతవర్షే ఇంద్రకసేరుతామ్రకబస్తి పున్నాగంధర్వ సౌమ్యవర్ణభరతాఖ్య నవకండానాం మధ్యే భరతఖండే మహాసరోరుహాకార 50 యోజన విస్తీర్ణ భూమండలే 1,00,000 యోజన విస్తీర్ణ జంబూద్వీపే దండకారణ్యే ప్రజాపతిక్షేత్రే కర్మభూమౌ అవంతి కురుక్షేత్ర సముద్రేకాగా పురదిగ్భాగే మేరోర్దక్షిణే పార్శ్వే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే సకల దేవతా సన్నిధౌ మమ అనేక జన్మసు ఇహ జన్మని చ హే దక్షిణవర్యంతం బాల్యయౌవన కౌమారవార్ధకేషు నగసే ప్రకాశే చ ఆవర్త అనావర్త మహాపాతక సమస్తిరుతక్షయార్థం వసపూర్వేషాం వసాపరేషాం వంశ్యానాం మాతృవంశ్యానాం సర్వేషాం పితॄణాం కుంభీపాకధామాతపసంగాత కాలసూత్రాది వివిధేభ్యో మహాఘోరేభ్యో నరకేభ్యః ఉత్తీర్య శ్రీహరలోకే నివాసిత్యర్థం ద్విగుణీకృత అగ్నిష్టోమతిరాత్రాప్తోర్యామ శాంతపర వాజపేయ పౌండరీకాశ్వమేధాది కథకృతో పుణ్యఫలావాప్యర్థం ఆమోద ప్రమోద సంమోద వైకుంఠాఖ్యలోకేషు సాలోక్య సామీప్య సారూప్య సాయుజ్యమితి చతుర్విధమోక్షబలసిద్ధ్యర్థం శ్రీ వికణో మునీంద్రమతానుసార్భిః భృగ్వాదిర్మన్వాదిర్వసిష్టాదిభిః దివ్య మహర్షిభిరుక్త గృహ్యధర్మశాస్త్ర పురాణ ఇతిహాస ప్రతిపాద కన్యాదాన కల్పోక్త సకల ఫలావాప్యర్థం కన్యాదానం కరిష్యే. అస్య శ్రీమదాదినారాయణస్య అనేకకోటి బ్రహ్మాండనాయకస్య అనంత కళ్యాణ గుణగణ గాంభీర్యస్య దివ్యమంగళ విగ్రహస్య సుదర్శన పాంచజన్య కౌమోదకీరందక శారంగాది దివ్యపంచాయుధరస్య శ్రీమతో వైకుంఠనాయకస్య శ్రీమద్వైకానసభవచ్ఛాస్త్రోక్తమార్గేణ ఆంగీర్ష భారగస్పత్య భారద్వాజత్రకారుషయ ప్రవరాన్విత
भारद्वासगोत्रोद्भवस्य पञ्चव्यूहवेदेन प्रवर्तमानस्य परतत्त्वविभवव्यूह अन्तर्गामी अर्चावतारस्वरूपस्य श्रीमहाविष्णोः परब्रह्मणो नत्रे आङ्गीर्षभारगस्पत्य भारद्वाजत्रयाऋषयप्रवरान्मुत भारद्वासगोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृतिस्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात् उत्पत्तिस्थले कारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गीर्षभारगस्पत्य भारद्वाजत्रयाऋषयप्रवरान्मुत भारद्वासगोत्रोद्भवस्य समस्तदेवता निकुटमकुटमनिगणविजृम्भित पदारविन्दस्य श्रीमहाविष्णोः आदिनारायणशर्मणः पुत्राय आङ्गीर्षभारगस्पत्य भारद्वाजत्रयाऋषयप्रवरान्मुत भारद्वासगोत्रोद्भवाय भक्तलोकपरिपालनाय किरीटहारकेयूरदिव्याभरणभूषिताय श्रीवत्साङ्कितवक्षस्काय दिव्यकौस्तुभालङ्कृताय दिव्यपीताम्बरधराय दिव्यमाल्योशोभिताय प्रपन्नपारिजाताय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्यात्पुतनित्ययौवनस्वभावलावण्य तेजोरत्नाकराय सकलशाखाध्यायिनो अखिललोकपवित्रगोत्राय श्रवणनक्षत्रे मकररासौ जाताय श्रीश्रीनिवासस्वामी परब्रह्मणे वराय ऋग्यजुर्वेदाज्ञानीं भार्गवत्स्यवनाप्नुवान् औरवेदलपञ्चार्षयप्रवरान्मद भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं भ्रातूनां सुराङ्गना संसेवितपादारविन्दां श्रीमहाविष्णोः वक्षस्थलनिवासिनीम् आनन्दगुणात्मिकां मूलप्रकृतिरूपाम् उत्तरपल्गुणीनक्षत्रे कन्यारासौ जातां भृगोः सङ्कल्पतनकां श्रीदेवी नाम्नीमां कन्यां वृणीमहे दास्यामि कास्यपावत्सारणै ध्रुवत्रयार्षयप्रवरान्मुद काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सकलसुराङ्गना संसेवितपादारविन्दां श्रीमहाविष्णोः अत्यन्तमनोहरीम् अत्यन्तसौन्दर्यवतीं बहोश्यामलाङ्गीं रेवती नक्षत्रे मीनरासौ जातां कश्यप प्रजापते सङ्कल्पतनकां भूदेवी नाम्नीमां कन्यां वृणीमहे दास्यामि कन्यां कनकसम्पन्नां कनकाभरणैर्युतां दास्यां विष्णवेतुभ्यं ब्रह्मलोकजिगीषया कन्यां स्वलङ्कृतां सात्वीं श्रीलागसमेधसे भगतोऽहं प्रगच्छामि धर्मकामार्थिसिद्धये विश्वम्बरा सर्वभूता साक्षिणः सर्वदेवता इमां कन्यां प्रदास्यामि प्रीणां कमलापतिः कन्यादानमुहूर्तस्समुहूर्तोऽस्तु।
प्रजापतिः सोमगुं राजानमसृजताम् तन्त्रगो वेदा अन्वसृज्यन्ताम् तान् हस्ते कुरुता अधः सीता सावित्री श्रीदेव्यै नमः माङ्गल्यधारणं करोमि प्रजापतिः सोमगुं राजानमसृजता तन्त्रगो वेदा अन्वसृज्यन्ता तान् हस्ते कुरुता अधः सीता सावित्री भूदेव्यै नमः माङ्गल्यधारणं करोमि माङ्गल्यधारणमुहूर्तः सुमुहूर्तोऽस्तु అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక ఇతరుల వేడుకొంటేనేమి గలదు అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక ఇతరుల వేడుకొంటేనేమి గలదు అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక మోదముతో నొకమాని మొదల బోసిన నీరు పాదుకొని కొనకెక్కి ఫలించుగాక మోదముతో నొకమాని మొదల బోసిన నీరు పాదుకొని కొనకెక్కి ఫలించుగాక ఆది మూలమగు హరి ఆతుమ సేవించక ఆది మూలమగు హరి ఆతుమ సేవించక ఏ దైవములగన్నానేమి సెలవు అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక జామనదాంబదే యజ్ఞస్త్రే పౌత్రమకన్నరోధాత్ స్వాహా హిమామగ్నిస్త్రాగతాం గార్గపత్య ప్రజామస్యైన తృదీర్ఘమాయుః असोऽन्यवस्था जीवतामस्तु माता पौत्रमनुप्रपत्यदा गस्वाहा ओं भूस्वाहा ओं भुवस्वाहा ओं शिवस्वाहा ओं भूर्भुवस्वस्वाहा अवतेनमग्गुस्तादेवसवितप्रासावीः प्रणनागम्य अस्यां शोधो श्रीश्रीनाथसुरावैवाकमोत्सकर्माङ्गमुपासनाग्नो राजहोमं करिष्ये अवतेनमुन्यस्वा सहस्तेर्मुन्यस्वा देवसवितप्रसवां इमान् लाजानामित्यभिगार्याम् इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवधनात् तदग्नेरणमन्यताम् इयन्नार्यपभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेदन्ताम् ज्ञातयो मम स्वाहा इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनात् तदग्नेरणमन्यताम् इयन्नार्यपभ्रूतेऽग्नौ लाजानावपन्ति
दीर्घायुरस्तु मे पतिरेदन्तां ज्ञातयो मम स्वाहा इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनात् तदग्नेरणुमन्यताम् इयन्नार्युपभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेदन्तां ज्ञातयो मम स्वाहा ओं भूस्वाहा ओं भुवस्वाहा ओं शिवस्वाहा ओं भूर्भुवस्वस्वाहा अवितेनमग्गस्तादेनमग्गस्तासोस्तेनमग्गस्तादेव सविधप्रासावीः प्राणानागम्या अस्यां शोतो श्रीश्रीनासुनः वैवाहिकमहोत्सकर्माङ्गमोपासनाग्नो राजहोमान्ते सदोषप्रायश्चित्तार्धम् अथो देवैष्णवतिर्घोष्ये अवितिर्मन्यस्वा वीरमन्यस्वा सहस्तिर्मन्यस्वा देवसविधप्रसवा वों अतो देवा अवन्तनागतो विष्णुर्विचक्रमे पृथिव्या स्वाहा इदं विष्णुर्विचक्रमे त्रेधानदे पदं समोढमस्य भागं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः उदर्माणधारगन् स्वाहा विष्णोः कर्माणि पश्यति गतो अवतानि पस्पसे इन्द्रस्य गज्जस्सगा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरगः विविचक्षुरागः स्वाहा तद्विप्रासायुपण्यवो जाग्रवागं वस्समिन्दते विष्णोर्यत्परमं पदकः स्वाहा ओं भूस्वाहा ओं भुवस्वाहा ओं शिवस्वाहा ओं भूर्भुवस्वस्वाहा अवितेनमग्गस्तादेनमग्गस्तादेवसविधप्रासावीः प्राणानागम्याम् अस्यां शोतो श्रीश्रीनासुनः वैवाहिकमहोत्सकर्माङ्गमोपासनाग्नो कर्मसात् गुण्यार्थपृष्टान्तो होमं करिष्ये उदयमुन्यस्वा सहस्तिरमुन्यस्वा देवसविधप्रसवां वों विदस्य कर्मणोत्रीर्षं विद्वान् महाकरम् अग्नगे स्वाहा अग्नगेन्नाथाय स्वाहा अग्नगेन्नपतगे स्वाहा प्रजापतगे स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्य स्वाहा सर्वाभ्यो देवताभ्य स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं नमस्मै स्वाहा अग्नगे सृष्टकृते स्वाहा वास्तुपदे नमो वास्तुपतगे स्वाहा यन्म आत्मनो मिन्दापुतिग्नस्तत्पराः जतवेद वजर्षणि स्वाहा पुनरग्निश्चक्षुरदात् पुनरेन्द्रो बृहस्पतिः पुनर्मे अश्वनायं चक्षुरात्तमक्षो स्वाहा इष्टेभ्य स्वाहा वृदनष्टेभ्य स्वाहा वेषं दृष्ट्यै स्वाहा निष्कृत्यै स्वाहा दौराद्यै स्वाहा दैवीभ्य स्वाहा तनोभ्य स्वाहा हृद्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा ओं येदो ओषधिजीमहि स्वाहा समिदसीतेजो मयिदे स्वाहा यमस्य धीमहि मृत्योर्मे पाहि स्वाहा सूर्यचक्षुर्मे पाहि स्वाहा सोमचित्तं मे पाहि स्वाहा वायोर्धीमहि प्राणान्मे पाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे पाहि स्वाहा अग्निर्भुक्तग् स्वाहा वेदर्भुक्तग् स्वाहा द्योर्भुक्तग् स्वाहा पृथिवीभुक्तग् स्वाहा अग्निर्जेन्नग् स्वाहा वेदर्जेन्नग् स्वाहा द्योर्जेन्नग् स्वाहा पृथिवीजेन्नग् स्वाहा सप्तते अग्ने समिदः सप्त जग्मा सप्तऋषयः सप्तधाम प्रियाणि सप्तहोत्रा सुधात्वा गजन्ते सप्तगो नीराप्रणस्व गतेन स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो द्यौस्त्रिपदो पृथिवीस्त्रिपदो ब्रह्माद्यास्तृप्यन्ताम् अविदेनमग्गस्तादेनमग्गस्तादेवस्तेनमग्गस्तादेव सविधप्रासावी दक्षिणोत्तरवायतान् देवताभ्यो नमः गदासुखं यथास्थानं प्रतिष्ठापयामि सपनार्थं क्षेमाय पुनरागमनाय च पवित्रं मे भूयाः पूर्णमसे पूर्णं मे भूयाः सुदर्शन् मे भूयाः सर्वं मे भूयाः प्राच्यां दक्षिणायां मरीच्यां प्रतीच्यां ऊर्ध्वायाम् अधरायां मार्जगन्तां पश्चिमतः प्रतिपनया दक्षिणतः प्रतिपनया उत्तरतः प्रतिपनया पश्चिमतो विष्णोः स्तुतनमसि दक्षिणतो विष्णोः स्तुतनमसि उत्तरतो विष्णोः स्तुतनमसि प्राच्यां विष्णोः स्तुतनमसि सर्वान् प्रथमोह्य ग्रन्थिं विसृज्य अद्भिप्रोक्ष्य आप्यागन्तामिति जुहोति आप्यागन्तामापपोषदगोमृतां पृथुतगच्छतिवं गच्छतो न वृष्टिमेरग स्वाहा सुद्यन्तां देवसदनगं सुद्यन्तां देवसदनम् सर्वयज्ञकृतं भवेत् अग्निमाकृतगोर्भूतिः आदित्यः सोमो नमः त्रगाकुशं च पदग्ने कस्य वस्य त्रगाकुशं
यद्देवानां त्रया उषन्तन्मे अस्तत्रयागं दीर्घायुत्वाय फलाय शताय तदञ्च उत्तसे त्रयागुषम् आपोगतामगापवस्थानवोर्ध्ये सातना आपो जनगताचरः येत्ते अग्ने तेजस्ते नाहं तेजस्वी भूया संयत्ते अग्ने वर्चस्ते नाहं वर्चस्वी भूया संयत्ते अग्ने हरस्ते नाहं वरस्वी भूयासं मयि मेधां मयि प्रजां मयि यज्ञस्तेजो ददातु मयि मेधां मयि सूर्यो भ्राजो ददातु मन्त्रहीनं क्रियाहीनं भक्तिहीनं मुदासना यत्कन्तमयादेव परिपूर्णं तदस्ते भाषितानि होमकर्मात्मकानि वै यानि तेषामशेषेण कृष्णान् स्मरणं परं कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि सकलं परस्मै नारायणागे समर्पयामि सर्वं श्रीश्रीनिवासार्पणमस्तु ब्रह्मणे नमः सोमाय नमः पुनः पाद्यं पुनरर्घ्यं पुनराचमनीयं समर्पयामि यदा सकं विधास्तां प्रतिष्ठापयामि सुवनार्थं क्षेमाय पुनरागमनाय च अग्नये नमः गुणोपहारं समर्पयामि आज्योपहारं समर्पयामि अग्नये नमः आदित्यमगच्छ तत्सब्रह्मार्पणमस्तु सर्वं श्री श्रीभूमनीला समेत श्री श्रीनिवासार्पणमस्तु
పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు.